Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh, oh, Om Shri Ganeshaaya Namaha. Om Shri Saraswatyai Namaha. Om Shri Gurubhyo Namaha. Samasta Jana Kalyane Niratam Karunamayam Namami Chinmayam Devam Sadgurum Brahma Vidvaram Sadgurum Brahma Vidvaram Yo Antah Pravishya Mama Vacham Imam Prasuptam Sanjeevayatyakhila Shakti Dharasvadhamna अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम् ॐ नमो भगवते वासुदेवाय शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियम् कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे प्रथासुतम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः रमापतिपदाम्भोज परिस्फुरति मानसम् सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लादनारद पराशर पुण्डरीक व्यासम्बरीश शुकशौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानि मान् परमभागवतान् स्मरामि ॐ नमो भगवते वासुदेवाय जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदा यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सताम् वेद्यं वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनाम् नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने
नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यस्य भगवताख्या सर्वेषां भक्तिदा नृणां स एव करुणा सिन्धुः बोधितात्मा गुरुर्मम तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात् श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय पीताम्बरं करविराजितचक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि वातालयेशमनिशं हृदि भावयामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavad Mahapuran session. We are in Canto 3 and we are going to begin with a beautiful stuti, Brahmaji's stuti of chapter 9. We do not know whether we would be able to complete the chapter today because there are more than 40 verses. Let us see how much ever we can. Stuti will get complete. The ending part probably will not. Okay. So those who want to volunteer, please raise your hands. And Ajama, we'll start first with you. Brahmovacha ज्ञातोऽसि मेद्य सुचिरान्दनुदेह भाजाम् ज्ञातोऽसि मेद्य सुचिरान्ननुदेह भाजाम् तज्ज्ञायते भगवतो गतिरित्यवद्यम् न ज्ञायते भगवतो गतिरित्यवद्यम् नान्यत्वदस्ति भगवन्नपि तन्न शुद्धम् नान्यत्वदस्ति भगवन्नपि तन्न शुद्धम् माया गुणव्यतिकराद्य दुर्विभासि माया गुणव्यतिकराद्य दुरुर्विभासि रूपं यदेतदवबोधरसोदयेन रूपं यदेतदवबोधरसोदयेन शश्वन्निवृत्ततमसः सदनुग्रहाय शश्वन्निवृत्ततमसः सदनुग्रहाय आदौ गृहीतमवतारशतैकबीजम् आदौ गृहीतमवतारशतैकबीजम् यन्नाभिपद्मभवनादहमाविरासम् नातः परं परमयद्भवतः स्वरूपम् नातः परं परमयद्भवतः स्वरूपम् आनन्दमात्रमविकल्पमविद्धवर्चः आनन्दमात्रमविकल्पमविद्धवर्चः पश्यामि विश्वसृजमेकमविश्वमात्मन् पश्यामि विश्वसृजमेकविश्वमात्मन् Again, Shruja, Sruja.
पश्यामि विश्वसृजमेकविश्वमात्मन् there is one Vishwamatma. Pashyami Vishwasrujamekama. That ma is full. पश्यामि विश्वसृजमेकमविश्वमात्मन् भूतेन्द्रियात्मकमदस्त उपाश्रितोऽस्मि. भूतेन्द्रियात्मकमदस्तमुपाश्रितोऽस्मि तद्वा इदं भुवनमङ्गलमङ्गलाय. तद्वा इदं भुवनमङ्गलमङ्गलाय ध्यानेऽस्मनो दर्शितन्त उपासकानाम्. ध्यानेऽस्मनो दर्शितन्त उपासकानाम् तस्मै नमो भगवते नु विधेम तुभ्यम्. तस्मै नमो भगवते नु विधेम तुभ्यम् यो नादृतो नरकभाग्भिरसत्प्रसङ्गैः. यो नादृतो नरकभाग्भिरसत्प्रसङ्गैः एतु त्वदीयचरणाम्बुजकोशगन्धम्. हेतु त्वदीयचरणाम्बुजकोशगन्धम् जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतम्. जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतम् भक्त्या गृहीतचरणः परया च तेषाम्. भक्त्या गृहीतचरणः परया च तेषाम् नापैषिनाथ हृदयाम्बुरुहात् स्वपुंसाम्. नापैषिनाथ हृदयाम्बुरुहात् स्वपुंसाम् You have napaihi over there. नापै yeah. After napai, what is the word? नापैषिनाथ Okay. Because I heard napaihi, you said. नापैषिनाथ हृदयाम्बुरुहात् स्वपुंसाम्. नापैषिनाथ हृदयाम्बुरुहात् स्वपुंसाम् तावद्भयन्द्रविणगेहसुहृन्निमित्तम्. तावद्भयं द्रविणगेह सुहृन्निमित्तम् शोकस्पृहा परिभवो विपुलश्च लोभः. शोकस्पृहा परिभवो विपुलश्च लोभः तावन्ममेत्य सदवग्रह आर्तिमूलम्. तावन्ममेत्य सदवग्रह आर्तिमूलम् यावन्न ते घ्रिमभयं प्रवृणीत लोकः. यावन्न तेऽघ्रिमभयं प्रवृणीत लोकः दैवेन ते हतधियो भवतः प्रसङ्गात्. दैवेन ते हतधियो भवतः प्रसङ्गात् सर्वाशुभोपशमनाद्विमुखेन्द्रियाये. सर्वाशुभोपशमनाद्विमुखेन्द्रियाये कुर्वन्ति कामसुखलेशलवायदीनाः. कुर्वन्ति कामसुखलेशलवायदीनाः लोभाभिभूतमनसो कुशलानि शश्वत्. लोभाभिभूतमनसो कुशलानि शश्वत् कृत्तृत्रिधातुभिरिमा मुहुरर्द्यमानाः. क्षुत्रुत्रिधातुभिरिमा मुहुरज्यमानाः शीतोष्णवातवर्षैरितरेतराच्च. शीतोष्णवातवर्षैरितरेतराच्च कामाग्निनाच्युतरुषा च सुदुर्भरेण. कामाग्निनाच्युतरुषा च सुदुर्भरेण
दुर्भरेण सम्पश्यतो मनौरुक्रमसीदते मे सम्पश्यतो मनवुरुक्रम सीदते मे यावत् पृथक्त्वमिदमात्मन इन्द्रियार्थमायाबलम् भगवतो जन ईश पश्ये यावत् पृथक्त्वमिदमात्मन इन्द्रियार्थमायाबलं भगवतो जन ईश पश्येत् तावन्न संसृतिरसौ प्रतिसङ्क्रमेत तावन्न संसृतिरसौ प्रतिसङ्क्रमेत व्यर्थापि दुःखनिवहं वहति क्रियार्था व्यर्थापि दुःखनिवहं वहति क्रियार्था Okay, so you can do till here. Okay. ब्रह्मोवाच Brano ba brahmhovacha ब्रह्मोवाच ज्ञातोऽसि मेद्य सुचिरान्ननु देहभाजाम् न ज्ञायते भगवतो गतिरित्यवद्यम् नान्यत्वदस्ति भगवन्नपि तन्न शुद्धम् मायागुणव्यतिकराद्यदुर्विभासि रूपं यदेतदवबोधरसोदयेन शश्वन्निवृत्ततमसः सदनुग्रहाय आदौ गृहीतमवतारशतैकबीजम् यन्नाभिपद्मभवनादहमाविरासम् नातः परं परमयद्भवतः स्वरूपम् आनन्दमात्रमविकल्पमविद्धवर्चः पश्यामि विश्वसृजमेकमविश्वमात्मन् भूतेन्द्रियात्मकमदस्त उपाश्रितोऽस्मि तद्वा इदं भुवनमङ्गलमङ्गलाय ध्यानेऽस्मनो दर्शितन्त उपासकानाम् तस्मै नमो भगवते नु विधेम तुभ्यम् यो नाधृतो नरकभाग्विरसत्प्रसङ्गैः एतत्त्वदीयचरणाम्बुजकोशगन्धम् जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतम् भक्त्या गृहीतचरणः परया च तेषाम् नापैशिनाथ हृदयाम्बुरुहात् स्वपुंसाम् तावद्भयं द्रविणगेहसुहृन्निमित्तम् शोकस्पृहा परिभवो विपुलश्च लोभः तावन्ममेत्य सदवग्रह आर्तिमूलम् यावन्न तेऽङ्घ्रिमभयं प्रवृणीत लोकः देवैन देहत धियो देवैन दैवेन sorry दैवेन ते हत धियो भवतः प्रसङ्गात् सर्वाशुभोपशमनाद् विमुखेन्द्रियाये कुर्वन्ति कामसुखलेशलवाय दीनाः लोभाभिभूतमनसो कुशलानि शश्वत् क्षुत्रुत्रिधातुभिरिमामुहुर्रध्यमानाः शीतोष्णवातवर्षैरितरेतराच्च कामाग्निनाच्युतरुषा च सुदुर्भरेण सम्पश्यतो मनवुरुक्रमसीदते मे यावत् पृथक्त्वमिदमात्मन इन्द्रियार्थमायाबलं भगवतो जन ईश पश्येत् तावन्न संसृतरसौ प्रतिसङ्क्रमेत व्यर्थापि दुःखनिवहं वहति क्रियार्था. Excellent. Thank you, Rajamma. It's always so nice to hear your chant. Thank you. Thank you, ma'am.
Let's see the meaning. Brahma said, "It is after a very long time that I have come to know you today. It is really shameful that living beings should fail to realize the true nature of the Lord. In fact, there is nothing other than you. And even that which appears to exist is not real. For when the equilibrium of the gunas of Maya is disturbed, it is you alone who appear as many. The light of wisdom, which is synonymous with joy, being ever manifest in you, the darkness of ignorance can never approach you. This form, which is the seed of hundreds of forthcoming avatars, and from the lotus sprung, from whose navel I have emanated, has been assumed by you for the first time, just in order to show your grace to the worshippers. I do not regard your essence, which is purely blissful and undifferentiated, and of the nature of unobscured effulgence, as something other than this form of yours, O Supreme Spirit. That is why I have taken refuge in this very form, which, thou creating the universe, is yet beyond the universe and is the source of all the five elements and 10 indriyas. It is for the good of your worshipper and me, O source of blessings to the world, that you have revealed this form of yours to me. I make obeisance again and again to you, who are disregarded only by people that are addicted to the pleasures of sense and thus deserve a place in hell. O Lord, you never leave the lotus heart of your devotees, who take in through the opening of the ears the fragrance, delightful glory of your lotus feet wafted by the breeze of the Vedas, your feet being held fast by the cords of the supreme devotion. A man is subject to fear, grief, covetousness, ignominy, and inordinate greed proceeding from wealth, house, and kinsmen. Nay, he is obsessed with a false sense of mindness in respect of the same, which is the root of all sorrow. Only so long as he does not take refuge in your feet with secure immunity from all fear. Programs connected with you, such as hearing and chanting of your praises, etc., destroy all evil. They have therefore been robbed of their wits by an unapropitious fate, who, having withdrawn their senses from such a program, remain constantly engaged in sinful pursuits, their mind possessed with covetousness for the most trivial pleasures of sense, and feeling miserable on that account. It pains my soul, O immortal Lord of infinite power, to see these creatures being repeatedly tormented by hunger and thirst, by the three humors, flatulence, bile, phlegm, the vata, pitta, and kapha, by cold, heat, storm, and rain, as well as by one other, and by the unbearable fire of passion, as also by anger. So long as a man, O Lord, continues to regard himself as apart from other than Lord yourself, on account of your Maya, which stands between you and him, in the shape of the senses and their objects, the cycle of birth and death will not cease for him. Though this cycle has no reality, it is a perennial source of sorrows, for through this a man reaps the fruit of his actions. So within first 9 verses itself, the entire gist has come up so beautifully. And when we will hear it in Veena's audio later, it will be all the more sweeter to keep on listening in a repeat mode and reinforcing these beautiful sentences which Brahmaji has offered to Lord at his darshan. We remember the previous chapter, right? He was not seeing anything. There was only water. He went down deep through that stalk from which he came. There was nothing.
And then after so many thousands of years of tapas, when Lord has revealed, this is what he had to tell Lord. ब्रह्मोवाच ज्ञातोऽसि मेद्य सुचिरान्ननुदेह भाजाम् न ज्ञायते भगवतो गतिरित्यवद्यम् नान्यत्वदस्ति भगवन्नपि तन्न शुद्धम् माया गुणव्यतिकराद्य दुरुर्विभासि रूपं यदेतदवबोधरसोदयेन शश्वं निवृत्ततमसः सदनुग्रहाय आदौ गृहीतमवतारशतैकबीजम् यन्नाभिपद्मभवनादः माविरासम् नातः परं परमयद्भवतः स्वरूपम् आनन्दमात्रमविकल्पमविद्धवर्चः पश्यामि विश्वसृजमेकमविश्वमात्मन् भूतेन्द्रियात्मकमदस्तौपाश्रितोऽस्मि तद्वा इदं भुवनमङ्गलमङ्गलाय ध्याने स्मनो दर्शितन्त उपासकाना तस्मै नमो भगवते नु विधेम तुभ्यं यो नादृतो नरकभाग्भिरसत्प्रसङ्गैः एतु त्वदीयचरणाम्बुजकोशगन्धम् जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतम् भक्त्या गृहीतचरणः परया च तेषाम् नापैषिनाथ हृदयाम्बुरुहात् स्वपुंसा तावद्भयन्द्रविणगेह सुरं निमित्तम् शोकस्पृहा परिभवो विपुलश्च लोभः तावन्ममेत्य सदवग्रह आर्तिमूलम् यावन्न तेऽघ्रिमभयं प्रवृणीत लोकः प्रवृणीत is not विद्वा प्रवृणीत लोकः दैवेन ते हतधियो भवतः प्रसङ्गात् सर्वाशुभोपशमनाद् विमुखेन्द्रियाह्ये कुर्वन्ति कामसुखलेशलवाय दीनाः लोभाभिभूतमनसो कुशलानि शश्वत् क्षुत्रुत्रिधातुभिरिमा मुहुरर्द्यमानाः शीतोष्णवातवर्षैरितरेतराच्च कामाग्निनाच्युतरुषा च सुदुर्भरेण सम्पश्यतो मनोरुक्रमसीदते मे यावत् पृथक्त्वमिदमात्मन इन्द्रियार्थमायाबलम् भगवतो जन ईश पश्येत् तावं न संसृतिरसौ प्रतिसङ्क्रमेत व्यर्थापि दुःखनिवहं वहति क्रियार्था Next 9 verses, Letaji. You switched off your camera. Number 9, number 10. Sorry. अन्ध्यापुरार्थकरणानिशि निश्शयानाः अन्ध्याकृतार्थकरणानिशि निश्शयानाः नानामनोरथधिया क्षणभग्ननिद्राः नानामनोरथधिया क्षणभग्ननिद्राः दैवाहतार्थरचनार्षयोऽपि देव दैवाहतार्थरचनार्षयोऽपि देव युष्मत्प्रसङ्गविमुखा इह संसरन्ति युष्मत्प्रसङ्गविमुखा इह संसरन्ति त्वं भावयोगपरिभावितहृत्सरोज
त्वं भावयोगपरिभावितहृत्सरोज No. Next is a swara. So there will be a visarga. Oh. Tvam bhava yoga paribhavita hrutsarojah. त्वं भावयोगपरिभावितहृत्सरोजः आसे श्रुते क्षितपथो ननुनाथ पुंसा. आसे श्रुते क्षितपथो ननु नाथ पुंसाम् यद्यद्धिया च यद्यद्धिया तौरुगाय विभावयन्ति. यद्यद्धियात उरुगाय विभावयन्ति तत्तद्वपुः प्रणयसे सदनुग्रहाय. तत्तत्त्वपुः प्रणयसे सदनुग्रहाय नाति प्रसीदति तथोपचितोपचारैः. नाति प्रसीदति तथोपचितोपचारैः आराधितः सुरगणैः हृदि बद्धकामैः. आराधितः सुरगणैर्हृदि बद्धकामैः यत्सर्वभूतदयया सदलभ्ययैकः. यत्सर्वभूतदयया सदलभ्ययैकः नानाजनेष्ववहितः सुहृदन्तरात्मा. नानाजनेष्वहितः सुहृदन्तरात्मा पुंसामतो विविधकर्मभिरध्वराद्यैः. पुंसामतो विविधकर्मभिरध्वराद्यैः धीरध्वराद्यैः. पुंसामतो विविधकर्मभिरध्वराद्यैः. पुंसामतो विविधकर्मभिरध्वराद्यैः दानेन चोग्रतपसा व्रतचर्यया च. दानेन चोग्रतपसा व्रतचर्यया च आराधनं भगवतस्तव सत्क्रियार्थः. आराधनं भगवतस्तव सत्क्रियार्थः धर्मोऽर्पितः कर्हि चिद्ध्रियते न यत्र. धर्मोऽर्पितः कर्हिचित् ध्रियते न यत्र शश्वत्स्वरूपमहसैव निपीतभेदमोहाय बोधभीषणाय नमः परस्मै. शश्वत्स्वरूपमहसैव निपीतभेदमोहाय बोधधिषणाय नमः परस्मै विश्वोद्भवस्थितिलयेषु निमित्तलीलारासाय ते नम इदं चक्रुमेश्वराय. विश्वोद्भवस्थितिलयेषु निमित्तलीलारासायते नम इदं चक्रुमेश्वराय यस्यावतार गुणकर्म विडम्बनानि. यस्यावतार गुणकर्म विडम्बनानि नामानि येषु विगमे विवशा गृह्णन्ति. नामानि येषु विगमे विवशा गृह्णन्ति तेनैकजन्मशमलं सहसैव हित्वा. तेनैकजन्म शमलं सहसैव हित्वा संयान्त्यपावृतमृतन्तमजं प्रपद्ये. संयान्त्यपावृतमृतं तमजं प्रपद्ये
योवाहं च गिरिशश्च विभुः स्वयं च यो वा अहं च गिरिशश्च विभुः स्वयं च स्थित्युद्भव प्रलय हेतव आत्ममूलम् स्थित्युद्भव प्रलय हेतव आत्ममूलम् हित्वा त्रिपात् भित्त्वा त्रिपाद्ववृध एक उरुप्ररोहः भित्त्वा त्रिपाद्ववृथ एक उरुप्रहोहः प्ररोरः उरुप्ररोह भित्त्वा त्रिपाद्ववृथ भित्त्वा त्रिपाद्ववृथ एक उरुप्ररोहः त्रिपात् ववृध भित्त्वा त्रिपाद्ववृथ एक उरुप्ररोरः प्ररोरः sorry प्रहोहः आ, उरुप्रहोहः भित्त्वा त्रिपाद्ववृध एक उरुप्ररोहः भित्त्वा त्रिपाद्ववृथ एक उरुप्ररोहः करेक्ट तस्मै नमो भगवते भुवनद्रुमाय तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्म निरतः कुशले प्रमत्तः लोको विकर्म निरतः कुशले प्रमत्तः कर्मण्ययन्त्वदुदिते भवदर्चने स्वे कर्मण्ययन्त्वदुदिते भवदर्चने स्वे यस्तावदस्य बलवानिह जीविताशाम् यस्तावदस्य बलवानिह जीविताशाम् सद्यश्चिनत्यनिमिषाय नमोऽस्तु तस्मै सद्यश्चिनत्यनिमिषाय नमोऽस्तु तस्मै यस्माद्बिभेम्यहमपि यस्माद्बिभेम्यमहमपि द्विपरार्धधिष्ण्यम् धिष्ण्यम् is it? धिष्ण्यम् यस्माद् विधेम्यहमपि द्विपरार्धधिष्ण्यम् अध्यासितः सकललोकनमस्कृतं यत् अध्यासितः सकललोकनमस्कृतं यत् नमस्कृतं यत् अध्यासितः सकललोकनमस्कृतं यत् ते पेतपो बहुसवो वरुरुत्समानः ते पेतपो बहुसवो वरुरुत्समानः तस्मै नमो भगवते धिमुखाय तुभ्यम् Is it Makhaya or Mukhaya? मखाय तस्मै नमो भगवते धिमखाय तुभ्यम् तस्मै नमो भगवते धीमखाय तुभ्यम् These 9 verses. अन्ध्यापृतार्थकरणानिशि निश्चयानाः नानामनोरथधिया क्षणभग्ननिद्राः दैवाहतार्थरचना ऋषयोऽपि देव युष्मत्प्रसङ्गविमुखा इह संसरन्ति त्वं भावयोगपरिभावितहृत्सरोजः आसे श्रुतेक्षितपतनुनाथ पुंसाम् यद्यद्धियात उरुगाय विभावयन्तः विभावयन्ति Oh, yanti. Yeah, because I wrote in a pencil, now I can't read it. Okay. Yadviyana urugaya vibhayayanti. विभावयन्ति
sorry. Yadhyayana urugaya vibha. Yadyadhyata urugaya. Yadhyata urugaya vibhavayanti. Tattvapuh pranayase sadanugrahaya. Nati prasidati tathopachitopacharaihi. Aradhitas suraganairhridi baddhakamaihi. Yat sarvabhutadayaya sadalabhyayikaha. Labhyaikaha. Yat sarvabhutadayaya sadalabhyayikaha. Nana janeshvavahitas suhrudantaratma. Pumsamato vividha karma bhiradvaratyaihi. Danena chogra tapasa vratacharyaya cha. Aradhanam bhagavatastava sakriyarthaha. Dharmorpitah karhichit ध्रियते न यत्र शश्वत स्वरूपमहसैव निपीत भेदमोहाय बोधधिषणाय नमः परस्मै विश्वोद्भवस्थितिलयेषु निमित्तलीलारासाय ते नमैदं चकृग्नेश्वराय यस्यावतार गुणकर्म विडम्बनानि नामानि ये सुविगमे विवशा गृह्णन्ति तेनैकजन्म शमलं सहसैव हित्वा संयान्त्यपावृतमतन्तमजं प्रपद्ये यो वा अहं च गिरिशश्च विभुः स्वयं च भव प्रलय हेतव आत्ममूलम् भित्वा त्रिपाद्ववृथ एक उरुप्ररोहः तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्म निरतः कुशले प्रमत्तः कर्मण्ययन्त्वदुदिते भवदर्चने स्वे यत्तास्वदस्य बलवानिह जीवताशां सद्यश्चिन्नत्य निमिषाय नमोऽस्तु तस्मै यस्माद्बिभेम्यः Yaschinatya nimishay. Sadyaschinatya. Oh, okay. Sadyaschinatya nimishaya namostu tasmai yasmadbibhemyahamapi viparardhadhishnyan. No, is it dhishnyam, no? Dishnyam. Yasmadbibhemyahamapi Yasmadbibhemyahamapi viparardhadhishyam adhyasita sakalalokanamaskritayyat tepe tapo bahusavo varurutsamanah tasmai namo bhagavate dhimakhaya tubhyam. Thank you, Lataji. Very nice voice. Naturally, that Shruti is there in the voice, so it's very nice to hear. This book is different. It's not the usual. That's why I'm finding it hard also to read. No problem. But the voice covers it all. So, thank you, Lataji. Lalitaji, continue from there. Tiryang manusya vibudhadishu jivayonishu. तिर्यं मनुष्य विबुद्धादिषु जीवयोनिषु आत्मेच्छयात्मकृतसेतु परीप्सयायः आत्मेच्छयात्मकृतसेतु परीप्सयायः. And if you want to continue it and not break, if you can hold,
तिर्यं मनुष्य विबुधादिषु जीवयोनिष्वात्मेच्छयात्मकृत सेतु परीप्सयायः. Both are okay, but Jivayonishu, we write over there and keep so that we know how the Sandhi has formed. Otherwise, we will break at odd places in odd ways. दिर्यं मनुष्य विबुधादिषु जीवयोनिष्वात्मेच्छयात्मकृत सेतु परीप्सयायः. रेमे निरस्तरतिरप्यवरुद्ध देहः. रेमे निरस्तरतिरप्यवरुद्ध देहः. तस्मै नमो भगवते पुरुषोत्तमाय. तस्मै नमो भगवते पुरुषोत्तमाय. यो विद्ययानुपहतोऽपि दशार्धवृत्त्या. यो विद्ययानुपहतोऽपि दशार्धवृत्त्या. निद्रामुवाह जठरीकृतलोकयात्रः. निद्रामुवाह जठरीकृतलोकयात्रः. अन्तर्जले हि अन्तर्जले what is happening? अन्तर्जले हि कशिपुस्पर्शानुकूलाम्. अन्तर्जले हि कशिपुस्पर्शनु स्पर्शानुकूला. अन्तर्जले हि कशिपुस्पर्शानुकूला. भीमोर्मिमालिनि जनस्य सुखं विवृण्वन्. भीमोर्मिमालिनि जनस्य सुखं विवृण्वन्. यन्नाभिपद्मभवनादहमासमीड्य. यन्नाभिपद्मभवनादहमासमीड्य. लोकत्रयोपकरणो यदनुग्रहेण. लोकत्रयोपकरणो यदनुग्रहेण. तस्मै नमस्त उदरस्थ भवाय योगनिद्रावसानविकसन्ननिलेक्षणाय. तस्मै नमस्त उदरस्थ भवाय योगनिद्रावसानविकसन्निलेक्षणाय. विकसन्ननिलेक्षणाय. Shall I read for total? Okay. तस्मै नमस्त उदरस्थ भवाय योगनिद्रावसानविकसन्निलेक्षणाय. That you are missing that one over there. निद्रावसावविकसन्नलिनेक्षणाय. Correct. सोऽयं समस्तजगतां सुहृदेक आत्मा. सोऽयं समस्तजगतां सुहृदेक आत्मा. सत्त्वेन यन्मृडयते भगवान् भगेन. सत्त्वेन यन्मृडयते भगवान् भगेन. तेनैव मे दृशमनुस्पृशताद्यथाहम्. तेनैव मे दृशमनुस्पृशताद्यथाहम्. द्रक्ष्यामि पूर्ववदिदं प्रणतप्रियोऽसौ. द्रक्ष्यामि पूर्ववदितं प्रणतप्रियोऽसौ. एष प्रपन्नवरदो रमयात्मशक्त्या. एष प्रपन्नवरदो रमयात्मशक्त्या. यद्यत् करिष्यति गृहीतगुणावतारः. यद्यत् करिष्यति गृहीतगुणावतारः. तस्मिन् स्वविक्रममिदं सृजतोऽपि चेतः. तस्मिन् स्वविक्रममिदं सृजतोऽपि चेतः. युञ्जीत कर्मशमलं च यथा विजह्या. युञ्जीत कर्मशमलं च यथा विजह्याम्.
नाभिहृदादिह सतोऽम्भसि यस्य पुंसः नाभिहृदादिगततोऽम्भसि यस्य पुंसः विज्ञानशक्तिरहमासनमनन्तशक्तेः विज्ञानशक्तिरहमासमनन्तशक्तेः रूपं विचित्रमिदमस्य विवृण्वतो मे रूपं विचित्रमिदमस्य विवृण्वतो मे मारीरिशिष्टनिगमस्य गिरां विसर्गः मारीरिशिष्टनिगमस्य गिरां विसर्गः ऋशिष्ट मारीरिशिष्टनिगमस्य गिरां विसर्गः सोऽसावदभ्रकरुणो भगवान् विवृद्धप्रेम स्मितेन नयनाम्बुरुहं विजृम्भन् सोऽसावदभ्रकरुणो भगवान् विवृद्ध प्रेमस्मितेन नयनाम्बुरुहं विजृम्भन् उत्थाय विश्वविजयाय च नो विषादम् उत्थाय विश्वविजयाय च नो विषादम् माध्यागिरापनयतात् पुरुषः पुराणः माध्व्यागिरापनयतात् पुरुषः पुराणः नेक्स्ट मैत्रेय उवाच मैत्रेय उवाच स्वसंभवं निशाम्य सारी ससम्भवं निशाये स्वसंभवं निशाम्यैवम् ससम्भवं निशाम्यैवं तपविद्यो समाधिभिः स्वसंभवं येषां दैवं ततो तपोनु विद्या समाधि एवं तपो विद्या समाधिभिः श्रुत्वा Okay, we'll come back to this. You do from a 19 to 25. We'll come back to this because that stuti was so intense. Now to come back, even if we have not understood the meaning, to come back after the stuti is really tough. Go ahead from 19. I will get it. तिर्यं मनुष्यविबुधादिषु जीवयोनेष्वात्मेचयात्मकृतसेतुपरीप्सया यः रेमेणिरस्तरितप्यवरुद्धदेहस्तस्मै नमो भगवते पुरुषोत्तमाय यो विद्ययानुपहतोऽपि दशार्धवृत्या निद्रामुवागजठरीकृतलोकयात्रः अन्तर्जले हि Kashipusprshanukula. अन्तर्जले हि कशिपुस्पर्शानुकूला भीमोर्मिमालिनि जनस्य सुखं विवृण्वन् यन्नाभिपद्मभवनादहमासमीड्य लोकत्रयोपकरणो यदनुग्रहेण तस्मै नमस्त उदरस्थ भवाय योगनिद्रावसा तस्मै नमस्त उदरस्थ भवाय योगनिद्रावसान विकसन्न सन्नलिनेक्षणाय सोऽयं समस्तजगतां सुहृदेक आत्मा सत्त्वेन यन्मृण्यते भगवान् भगेन तेनैव मे दृशमनुस्पृशतात्यथाहं द्रक्ष्यामि पूर्ववदिदं प्रणतिप्रयोऽसौ
एष प्रपन्नवरदो रमयात्मशक्त्या यद्यत् करिष्यति गृहीतगुणावतारः तस्मिन् स्वविक्रममिदं सृजतोऽपि चेतः युञ्जीत कर्मशमलं च यथा विजह्य नाभिहृदादिह्यसतोऽम्भसि यस्य पुंसः विज्ञानशक्तिरहमासमनन्तशक्तेः रूपं विचित्रमिदमस्य विवृण्वतो मे मारीरिषीष्टनिगमस्य गिरां विसर्गः सोऽसावदभ्रकरुणो भगवान् विवृद्ध प्रेमस्मितेन नयनाम्बुर्हं विजृम्भन् उत्थाय विश्वविजयाय च नो विषादम् माध्व्याकिरापनयतात् पुरुषः पुराणः मैत्रेय उवाच मैत्रेय उवाच You're right. Swasambhavam nishamyaivam. You're correct. You started correctly. स्वसंभवन् निशाम्यैवम्. Thank you, Reena. स्वसंभवो निशाम्यैवम् तपो विद्या समाधिभिः तपो विद्या समाधिभिः यावन्मनोवचस्तुत्वा विररामसखिन्नवत् अथाभिप्रेतमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्णचेतसन्तेन कल्पव्यतिकराम्भसा लोकसंस्थानविज्ञानः आत्मनः परिखिड्यतः तमाहागाधया वाचा sorry कश्मलं शमयन्निव these three. मैत्रेय उवाच ससंभवं निशाम्यैवं तपो विद्या समाधिभिः यावन्मनोवचस्तुत्वा विररामसखिन्नवत् अथाभिप्रेतमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्णचेतसं तेन कल्पव्यतिकराभसा लोकसंस्थानविज्ञानः आत्मनः परिखिद्यतः तमाहागाधया वाचा कश्मलं शमयन्निव. Thank you, Lalita ji. Nikhila ji, Srihari ji is also there. No, Varsha ji. Okay, because the time is up, when we will not have time to read, we'll have to rush the meaning through, which we should actually slowly read. We'll complete the shlokas. I will borrow the extra time, complete the shlokas, and next week we will revisit to read the meaning, and then we'll read the shlokas again. Okay. Shri Bhagavanuvacha Shri Bhagavanuvacha Ma Vedagarbhagas Tandrim. Yeah. Okay. Ma Vedagarbhagatat
इन्द्रीम् मा वेदगर्भगास्तन्द्रीम् मा वेदगर्भगात्रीम् सर्ग उद्यममावह सर्ग उद्यममवाहः सर्ग उद्यममावह सर्ग उद्यममवाहः maybe I'm hearing something. तन्मयापादितं ह्यग्रे तन्मयापादितं यन्मां प्रार्थयते भवान्. यन्मां प्रार्थयते Is only me or is it for everybody? Her mic towards the end is not her. Varshaji, there's another voice. I don't know from where the sound is being refracted. Even when I was chanting, I could hear, but hers not. Yeah, so maybe, is it this thing, there's echo or something, the sound? My echo is there. Not yours. When the other person chants, it is coming, not when you are chanting. Nothing hidden. Nikhilaji, could you chant that again? full verse Varshaji. Yanmam prarthayate bhavan. Sorry, I lost it. Yanmam prarthayate bhavan. Yanmam प्रार्थयते भवान् Towards the end, your voice is not heard. Bhuyastvantapatishtha भूयस्त्वन्तपातिष्ठ विद्याञ्चैव मदाश्रयाम् विद्यां चैव मदाश्रयाम् ताभ्यामन्तर्हृदि ब्रह्मन् ताभ्यामन्तर्हृदि ब्रह्मन् लोकान् द्रक्ष्यस्य पावृतान् लोकान् द्रक्ष्यस्य पावृतान् तथात्मनि लोके च तथात्मनि लोके च भक्तियुक्तः समाहितः भक्तियुक्तः समाहितः द्रष्टासि मां ततं ब्रह्मन् द्रष्टासि मां ततं मयि लोकां स्वमात्मनः मयि लोकां स्वमात्मनः यदा तु सर्वभूतेषु यदा तु सर्वभूतेषु दारुष्वग्निमिव स्थितम् दारुष्वग्निमिव स्थितम् प्रतिचक्षीतमाल्लोकः प्रतिचक्षीतमाल्लोकः जह्यात्तर्ह्येव कश्मलम् जह्यात्तर्ह्येव कश्मलम् यदा रहितमात्मानम् यदा रहितमात्मा भूतेन्द्रियगुणाशयैः भूतेन्द्रियगुणाशयैः स्वरूपेण मयोपेतम् स्वरूपेण मयोपेतम् पश्यन् स्वाराज्यमृच्छति पश्यन् स्वराज्यमृच्छति नानाकर्मवितानेन नानाकर्मवितानेन प्रजा बह्वीः सृक्षतः प्रजा बह्वीः सृक्षतः बह्वीः सृक्षतः प्रजा बह्वीः सृक्षतः नात्मावसीदत्यस्मिन् नात्मावसीदत्यस्मिन् न ending ते वर्षीयान्मदनुग्रहः देवर्षीयान् 2 3 4 5 6 7 8 नात्मावसीदत्यस्मिंस्ते 1 2 3 4 5 6 7 8 te you should come in the first pada 2 3 4 5 6 7 they should come in the first one नात्मावसीदत्यस्मिंस्ते नात्मावसीदत्यस्मिंस्ते वर्षीयान्मदनुग्रहः वर्षीयान्मदनुग्रहः ऋषिमाद्यन्न बध्नाति ऋषिमाद्यन्न बध्नाति पापीयां स्वां रजो गुणः पापीयां स्वं रजो गुणः
यन्मनोमयि निर्बद्धम् यन्मनोमयि निर्बद्धम् प्रजा संसृजतोऽपि ते प्रजा संसृजतोऽपि ते ज्ञातोऽहं भवता त्वद्य ज्ञातोऽहं भवता त्वद्य दुर्विज्ञेयोऽपि देहिनाम् दुर्विज्ञेयोऽपि देहिनाम् यन्मां त्वं मन्यसे युक्तम् यन्मां त्वं मन्यसे युक्तम् भूतेन्द्रियगुणात्मभिः भूतेन्द्रियगुणात्मभिः तुभ्यं मद्विचिकित्सायाम् तुभ्यं मद्विचिकित्सायाम् आत्मा मे दर्शितो बहिः आत्मा मे दर्शितो बहिः कालेन सलिले मूलम् नालेन सलिले मूलम् पुष्करस्य विचिन्वतः पुष्करस्य विचिन्वतः यच्चकर्थाङ्गमत्स्तोत्रम् यच्चकर्थाङ्गमत्स्तोत्रम् मत्कथाभ्युदयाङ्कितम् मत्कथाभ्युदयाङ्कितम् यद्वा तपसि ते निष्ठा यद्वा तपसि ते निष्ठा स एष मदनुग्रहः स एष मदनुग्रहः प्रीतोऽहमस्तु भद्रन्ते प्रीतोऽहमस्तु भद्रन्ते लोकानां विजयेच्छया लोकानां विजयेच्छया यदस्तौषीर्गुणमयम् यदस्तौषीर्गुणमयम् निर्गुणं मानुवर्णयन् निर्गुणं मानुवर्णयन् य एतेन पुमान् नित्यम् य एतेन पुमान् नित्यम् स्तुत्वा स्तोत्रेण मां भजेत् स्तुत्वा स्तोत्रेण मा भजेत् मां भजेत् तस्याशु सम्प्रसीदेयम् तस्याशु सम्प्रसीदेयम् सर्वकामवरेश्वरः सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैः पूर्तेन तपसा यज्ञैः दानैर्योगसमाधिना दानैर्योगसमाधिना राधन्निःश्रेयसं पुंसाम् राधन्निःश्रेयसं मत्प्रीतिस्तत्त्वविन्मतम् मत्प्रीतिस्तत्त्वविन्नमत् तत्त्वविन्मतम् मत्प्रीतिस्तत्त्वविन्मतम् अहमात्मात्मनान्धातः अहमात्मात्मनान्धातः प्रेष्ठः सन् प्रेयसामपि प्रेष्ठः सन् प्रेयसामपि अतो मयि रतिं कुर्यात् अतो मयि किं कुर्यात् देहादेर्यत्कृते प्रियः देहादिर्यत्कृते प्रियः सर्ववेदमयेनेदम् सर्ववेदमयेनेदम् आत्मनात्मात्मयोनिना आत्मनात्मयोनिना प्रजासृज यथा पूर्वम् प्रजासृज यथा पूर्वम् याश्च मय्यनुशेरते याश्च मय्यनुशेरते मैत्रेय उवाच मैत्रेय उवाच तस्मा एवं जगत्सृष्ट्रे तस्माय जगत्सृष्टे प्रधानपुरुषेश्वरः प्रधानपुरुषेश्वरः यजेदं स्वेन रूपेण यजेदं स्वेन रूपेण कञ्जनाभस्तिरो दधे कञ्जनाभस्तिरो दधे
ॐ तत्सत् ॐ तत्सत् इति श्रीमद्भागवते महापुराणे इति श्रीमद् महापुराणे पारमहंस्यां संहितायां पारमहंस्यां संहितायां तृतीयस्कन्धे तृतीयस्कन्धे नवमोऽध्यायः। नवमोऽध्यायः। हरि ओम् तत्सत्। हरि ओम् तत्सत्। Do it. I'll borrow 5 minutes from Daily Gita, though it's 10:15 almost. Please. श्रीभगवानुवाच मा वेदगर्भगतास्तन्द्रीं सर्ग उद्यममावः तन्मयापादितं ह्यग्रे यन्मां प्रार्थयते भवान् भूयस्त्वन्तपातिष्ठ विद्यां चैव मदाश्रयाम् ताभ्यामन्तर्हृदि ब्रह्मन् लोकान् द्रक्ष्यस्य पावृतान् तत आत्मानि लोके च भक्तियुक्तः समाहितः द्रष्टासि मां ततं ब्रह्मन् मयि लोकंस्त्वमात्मनः यदा तु सर्वभूतेषु धारुष्वग्निमिव स्थितं प्रति प्रतिचक्षि sorry प्रतिचक्षीति मां लोकः प्रतिचक्षीतमां लोकः जह्यात्तर्ह्येव कश्मलं यदा रहितमात्मानं भूतेन्द्रियगुणाशयैः स्वरूपेण मयोपेतं पश्यन् स्वराज्यमृच्छति नानाकर्मवितानेन प्रजा बह्वीः सुसृक्षतः नात्मावसीदत्य sorry वर्षाजी नात्मावसीदत्यस्मिंस्ते सीदत्यस्मिंस्ते सीदत्य that will be Advitva datyasminsते वर्षीयान्मदनुग्रहः ऋषिर्मद्यान्न बध्नाति पापीयं स्वं रजो गुणः यन्मनोमयि निर्बद्धं प्रजा संसृजतोऽपि ते ज्ञातोऽहं भवता त्वद्य दुर्विज्ञेयोऽपि देहिनां यन्मां त्वं मन्यसे युक्तं भूतेन्द्रियगुणात्मभिः तुभ्यं मद्विचित्कित्सायाम् आत्मा मे दर्शितो बहिः नालेन सलिले मूलं पुष्करस्य विचिन्वतः यच्च कर्थाङ्गमस्तोत्रं मत्कथाभ्युदयाङ्कितं यद्वा तपसि ते निष्ठा स एष मदनुग्रहः प्रीतोऽहमस्तु भद्रन्ते लोकानां विजयेच्छया यदस्तौर्षिर्गुणमयं निर्गुणं मनुवर्णयन् य एतेन पुमान् नित्यं स्तुत्वा स्तोत्रेण मां भजेत् तस्याशु सम्प्रसीदेयं सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैः दानैर्योगसमाधिना राधान्निःश्रेयसं पुंसां मत्प्रीतिस्तत्त्वविन्मतम् अहमात्मानां
अहमात्मात्मनान्धातः अहमात्मात्मनान्धातः प्रेष्ठः सन् प्रेयसामपि अतो मयि रतिं कुर्यात् देहार्दि यत्कृते प्रियः सर्ववेदमयेनेदम् आत्मानात्मानयोनिना प्रजासृजयता पूर्वम् मुनिना आत्मना आत्मनात्मात्मयोनिना आत्मनात्मात्मयोनिना आत्मनात्मयोनिना आत्मनात्मात्मयोनिना प्रजासृजयथा पूर्वं यश्च मय्यानुशेरते मैत्रेय उवाच तस्मायेवं जगत्सृष्ट्रे प्रधानपुरुषेश्वरः यजेदं स्वेन रूपेण स्थिरोदधे ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे नवमोऽध्यायः हरिः ॐ तत्सत् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ श्रीकृष्णार्पणमस्तु सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते. Next Friday we will have class. We'll be back from Guruvayur and the class will still be there. We'll see the meaning from verse number 9. Then we do the whole reading, and when the time is there, we'll go to the next chapter. Hari Om everyone. Hari Om. Thank you for Hari Om. joining. Thank Homework you. is just go through the meaning once, so in the mind the chapter is completed. It's very beautiful. Thank you. Hari Om. Thank you.